प्रियाः शास्त्री द्वितीयवर्षीयाः छात्राः व्याकरणमहाभाष्यस्य शब्दानुशासनप्रयोजनप्रसङ्गे चरणबद्धप्रकारेण शब्दः कः भवति, शब्दार्थश्च कः भवति, अनन्तरं केन प्रकारेण शब्दार्थस्य ज्ञानं भवति, तथा च शब्दप्रयोगे कृते सति यानि यानि वार्तिकानि पतञ्जलिना पठितानि महाभाष्ये तेषां सर्वेषां वार्तिकाणां किं तात्पर्यं भवति, यथा सिद्धे शब्दार्थसम्बन्धे इति अथवा शब्दानुशासन इति प्रस्तावे शब्दोपदेशः कः भवति वा सिद्धः शब्दः आकृतिपदार्थेन द्रव्येण केन प्रकारेण विनिगमकं भवति, अथवा लोकतः अर्थप्रयुक्तः शब्दः भवति, प्रयोगतः शब्दस्य प्रयोगस्य अर्थज्ञानं भवति, प्रयोगेण शास्त्रेण धर्मनियमः भवति इत्यादि सम्बन्धे यानि वार्तिकानि महाभाष्यकारद्वारा पठितानि तेषां सर्वेषां वार्तिकाणां विवेचनानन्तरं पुनः प्रश्नयति ग्रन्थकारः यत् किं पुनः शब्दस्य ज्ञाने धर्मो भवति। आहोस्वित् प्रयोगे इति प्रश्नः अस्ति ग्रन्थकारस्य। अस्मिन् सन्दर्भे ग्रन्थकारेण प्रश्नीयते किं पुनः शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे। महाभाष्यकारस्य इयं शैली अत्यन्ता रुचिकरा अस्ति। स्वयमेव प्रश्नं करोति, स्वयमेव प्रश्नः करोति, स्वयमेव तस्य उत्तरमपि ददाति, तथा आक्षेपः समाधानं समाधानान्तरम् आक्षेपान्तरम् इत्यादि सर्वासां चरणबद्ध प्रक्रियाणां प्रयोगः स्वस्मिन् ग्रन्थे महाभाष्यकारः करोति। अस्मिन्नेव क्रमे किं पुनः शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे भवति एकं वार्तिकं पठति ग्रन्थकारः। ज्ञाने धर्म इति चेत् तथा अधर्मः। ज्ञाने धर्म इति चेत् तथा अधर्मोऽपि प्राप्नोति। दृष्टान्तं ददाति, यो हि शब्दान् जानाति अपशब्दान् अपि असौ जानाति, यथैव शब्दज्ञाने धर्मः भवति तथैव अपशब्दज्ञानेऽपि अधर्मः भवति, अथवा भूयान् अधर्मः प्राप्नोति। यतः भूयांसः अपशब्दाः अल्पीयांसः शब्दाः। एकस्य शब्दस्य बहवो अपभ्रंशाः भवति। तद्यथा गौः इत्यस्य गावी, गोडी, गोता, गोपोतोलिका इत्येवम् आदयः अपभ्रंशाः शब्दाः भवन्ति। अनन्तरं पुनः आचार्य नियमः इति वाक्यं पठति। अग्रे कथयति, आचार्ये पुनर्षिर्नियमं वेदयते ते असुराः हेलयो हेलय इति कुर्वन्तः परा बभूवुः इति। अस्तु तर्हि प्रयोगे सर्वलोकस्य। यदि प्रयोगे धर्मः सर्वो लोकोऽभ्युदयेन युज्येत कश्च इदानीं भवतो मत्सरो यदि सर्वो लोकोऽभ्युदयेन युज्येत। न खलु कश्चिन् मत्सरः प्रयत्न अनर्थक्यं तु भवति, फलवता च नाम प्रयत्नेन भवितव्यं न च प्रयत्नः फलाद् व्यतिरेच्यः।
इत्यादि प्रकारेण बहुविचारान् अत्र महाभाष्यकारः ददाति। किं पुनः शब्दज्ञाने धर्मः आहोस्वित् तस्य प्रयोगे धर्मो भवति अधर्मो वा भवति इत्यस्मिन् पक्षे यदि चिन्तयति तर्हि एकः एव शब्दः भवति, एकेन शब्देन सम्यक् ज्ञानेन तथा च तस्य सुप्रयोगेण स्वर्गे लोके च कामधुग् भवति इत्याकारकं वाक्यं श्रुतौ पठितमस्ति। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवति। यदि एक एव शब्दः अस्ति तस्य एकस्य शब्दस्य सम्यक् प्रकारेण यदि तस्य ज्ञानं भवति, तस्य शब्दस्य अर्थज्ञानं भवति, तथा समुचितरूपेण सुप्रासंगिकरूपेण तस्य यदि प्रयोगो भवति प्रयोक्त्रा, तर्हि स्वर्गे च लोके चापि सः कामधुक् शब्दः भवति इत्थं चिन्तनीयं शास्त्रे। अस्य श्रुतिवाक्यप्रयोगस्य सम्यक् ज्ञातत्व अनुमानेन यः सम्यक् ज्ञातः भवति यत् एकैव शब्दः कामधुक् भवति। किं वा सम्यक् ज्ञानात् सुप्रयोगानुमानेन सुप्रयुक्तः कामधुक् भवति इत्यस्मिन् सम्बन्धे यदि चिन्ता भवति तर्हि अवश्यमेव भवति इति उत्तरम् आगच्छति। नाद्यः शब्दज्ञाने धर्मवद् अशब्दज्ञाने अधर्मस्यापि संभवेन अपशब्दबाहुल्यः भवति। शब्दज्ञाने धर्मवद् तथा अशब्दज्ञाने अधर्मः भवति इति चिन्ता शास्त्रे अस्ति एव। यतोहि शब्दज्ञाने एवं अपशब्दज्ञाने अधर्मः भवति इत्याकारकं वाक्यं ग्रन्थकारः निर्वक्ति महाभाष्ये ग्रन्थे। अग्रेपि कथयति अथवा भूयान् अधर्मः प्राप्नोति। तर्हि संभवेन अपशब्दबाहुल्यात् शब्दज्ञाने धर्मवद् तथा अशब्दज्ञाने अधर्मः एव भवति अस्मिन् न कश्चित् संशयः। यतोहि अधर्माधिक्यस्यैव संभवः। यथा ते असुराः हेलयो हेलय इत्यादि श्रुत्या प्रयोगात् एव अधर्मवत् धर्मोऽपि आचर्यते। ज्ञाने धर्मः इति वेदविरुद्धवचनं सः स्वस्मिन् प्रयोगे असुराः कुर्वन्ति। नापि द्वितीयः आकृतप्रयत्नस्यापि प्रयोगप्रवीणस्य फलसम्भवेन शास्त्रवैयर्थ्यं भवति। एवं हि न ज्ञाने धर्मो न प्रयोगे धर्मः, किन्तु या अग्निष्टोमेन यजते य उचैनं वेदेति इतिवत् शास्त्रज्ञानपूर्वक सुशब्दप्रयोगे एव धर्मः भवति। तर्हि एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवति इत्यादि श्रुतौ शास्त्रान्वितत्वं यत्प्रयुक्तत्वं च इति उभयम् उद्दिश्यैव कामधुक्त्वस्य अत्र विधानं भवति। तस्य विधानसामर्थ्यात् एव एकः शब्दः सम्यक् ज्ञातः इत्याकारकं यद्वाक्यमस्ति तस्य समाधानं वाक्यं तस्य सुप्रसंगं स्पष्टं भवति। अथवा शब्देन शब्दज्ञाने धर्मः भवति तथा अपशब्देन अपशब्दज्ञाने अधर्मः भवति इति प्रतिपादनस्य सुशब्दज्ञाने अपशब्दज्ञानद्वारा सहकारिकारणतया अपशब्दज्ञानपूर्वक शब्दज्ञाने धर्मस्य स्वीकारः कर्तव्यमेव करणीयमेव। यतोहि कूपखानक न्यायः अस्ति
तेन कूपखानकन्यायेन अपशब्दजन्यदोषनाशाच्च इति धर्मस्वीकारे क्षतिः विरहः भवति। हेलयो हेलय ते सुराः हेलयो हेलय इत्यादि श्रुतिविरोधस्तु यर्वाणस्तर्वाणः न भवति इत्यादि दोषादर्शनेन उक्तश्रुतेर्यज्ञ कर्मणि एव नियामकत्वात् भवति। एतेन स्पष्टं भवति यत् शब्दज्ञाने धर्मः आहोस्विते अस्य प्रयोगेऽपि धर्मः। यदि शब्दस्य शब्दज्ञानपूर्वकं तस्य आचरणं भवति तर्हि तस्मिन् धर्मः भवति, किन्तु अपशब्दज्ञानस्य यदि आचरणं भवति तर्हि तस्मिन् अधर्मोऽपि भवति इति सिद्धान्तम् अत्र स्पष्टितमस्ति। प्रियः शास्त्री द्वितीय